नाट्यशास्त्रस्य सप्तमाध्याये द्वितीयव्याख्याने भवतां सर्वेषाम् अहं स्वागतं कुर्वन् अतीव हर्षम् अनुभवामि। प्रथमे व्याख्याने भवन्तः सर्वेपि भावानां स्वरूपविषये पठितवन्तः। के विभावाः के च अनुभावाः इत्यपि ज्ञातवन्तः। तत्र विभावाः काव्यार्थाश्रिताः भवन्ति। विभावानां माध्यमेनैव अन्येषां भावानां प्रस्तुतिः भवति। सहृदयः विभावानां माध्यमेनैव अन्येषां भावानां विषये जानाति। अनुभावैः सह वस्तुतः भावः सहृदयानां पुरतः समुपस्थाप्यते इति भवद्भिः ज्ञातम्। एतदपि ज्ञातं यत् सामान्यगुणयोगेन सर्वेषां भावानां माध्यमेनैव रसस्य निष्पत्तिः भवति। इदानीं भरतमुनिः आदौ स्थायीभावानां व्याख्यानं करिष्यति। तदनन्तरं सः व्यभिचारिप्रतीनां भावानां व्याख्यानं करिष्यति। व्याख्यानात् स्थायीभावानां व्याख्यानात् पूर्वम् एकः महान् प्रश्नः समुदेति अस्माकं सर्वेषां मनसु, यत् यदि सर्वे भावाः एव सन्ति, यदि सर्वेषां गुणयोगेनैव रसः निष्पद्यते, तर्हि स्थायीभावानां कथम् एतावन् महत्त्वं वर्तते? सर्वेषां भावानां समानं महत्त्वं भवेत्। तस्मिन् विषये अत्राह इति पङ्क्तिः अस्ति। अत्राह, अत्र उच्यते, अत्र वदति, यदि काव्यार्थसंश्रितैः विभावानुभावव्यञ्जितैः एकोनपञ्चाशद्भावैः सामान्यगुणयोगेन अभिनिष्पद्यन्ते रसाः, तत् कथं स्थायिनः एव भावाः रसत्वम् आप्नुवन्ति? स्थायी भावाः रसाः स्मृताः इति काव्यप्रकाशेऽपि भवता पठितम्। अत्र अयमेव प्रश्नः आयाति, यत् काव्यार्थसंश्रितैः, काव्यार्थेषु आश्रिताः ये भवन्ति विभावानुभावाः, तैः विभावानुभावैः व्यञ्जितैः एकोनपञ्चाशद्भावैः, एकोनपञ्चाशद्भावैः अर्थात् 33 व्यभिचारी भावैः, अष्टौ स्थायीभावाः ये सन्ति तैः, अथ च अष्टौ सात्विकाः ये भावाः सन्ति तैः। तो एतेषां सर्वेषां सामान्यगुणयोगेन रसाः निष्पद्यन्ते। कस्यचित् एकेन भावेन, केनचित् एकेन भावेन रसस्य निष्पत्तिः न भवति। सर्वेषां तत्तत् रसोपयुक्तानां भावानां गुणयोगेन रसस्य निष्पत्तिः भवति। तो भवन्तः सिद्धान्तितवन्तः, भवतां सिद्धान्तः वर्तते यत् स्थायी भावः रसः स्मृतः, रसत्वं कः प्राप्नोति? रसत्वं प्राप्नोति स्थायी भावः एव। अन्ये सर्वे तस्य साहाय्याः भवन्ति, सहायताम् आचरन्ति। यदि तथा अस्ति, तत् कथं स्थायिनः एव? भावास्तु सर्वे भावाः। भवद्भिः भावानां व्याख्यानं यत् कृतं वर्तते, तत्र सर्वेषां भाव इत्येव संज्ञा दत्ता अस्ति। अतः भवता एतदपि वक्तव्यं यत् कथं स्थायिनः एव रसत्वम् आप्नुवन्ति, अन्ये सर्वे भावाः रसत्वं कथं न आप्नुवन्ति, कथं तेषां तावद् महत्त्वं नास्ति यावद् महत्त्वं स्थायीभावानां वर्तते। तत्र उत्तरं ते यच्छन्ति। उच्यते इति पङ्क्तिः वर्तते। उच्यते यथा हि समानलक्षणाः तुल्यपाणिपादोदरशरीराः समानांगप्रत्यंगाः अपि पुरुषाः कुलशील विद्याकर्मशिल्पविचक्षणत्वात् राजत्वम् आप्नुवन्ति तथैव तत्रैव च
अन्ये अल्पबुद्धयः तेषामेव अनुचराः भवन्ति तथा विभावानुभाव विचारिणः स्थायी भावान् उपाश्रिताः भवन्ति इति उत्तरं वर्तते। कथं? वयं सर्वे पुरुषाः अस्मासु किम् अस्ति? समानलक्षणाः पुरुषाः सन्ति सर्वे। समानं लक्षणं येषां ते समानलक्षणाः माने समानं स्वरूपं वर्तते। पुनः अस्माकं तुल्यपाणिः वर्तते। यथा द्वौ हस्तौ अन्येषां पुरुषाणां वर्तन्ते तथैव ममापि वर्तन्ते। द्वौ हस्तौ यथा अन्येषां पुरुषाणां वर्तेते तथैव ममापि वर्तेते। अथ च समान पादौ स्तः, समानम् उदरं वर्तते, समानं शरीरं वर्तते। सर्वेषां पुरुषाणां समानैव शरीर संरचना अस्ति। द्वे अक्षिणी वर्तेते, द्वौ कर्णौ वर्तेते, सर्वं समानं वर्तते। समान अंग प्रत्यंगाः समानांग प्रत्यंगाः अपि सन्ति। तो एवं एतद्दृष्ट्या सर्वे पुरुषाः समानाः एव सन्ति। किन्तु तेषु कश्चन पुरुषः कुलशील विद्या कर्म शिल्प विचक्षणत्वात्, कुल वैचक्षण्यात्, शील वैचक्षण्यात्, विद्या वैचक्षण्यात्, कर्म वैचक्षण्यात्, शिल्प वैचक्षण्याच्च कश्चन विशेषः एकस्मिन् पुरुषे भवत्येव। सर्वे पुरुषाः समानाकाराः सन्ति इति सत्यं, किन्तु कश्चन विशेषोऽपि तेषु वर्तते एव। अतः यः विशेषः पुरुषः वर्तते, यस्य विशेषकुले जनिः अस्ति, यः विशेषशीलवान् वर्तते, यः विशेष विद्यावान् वर्तते, यः विशेषं कर्म करोति, यः विशेषं शिल्पं जानाति, तत्र वैचक्षण्यं यत्किमपि वर्तते स एव राजत्वम् आप्नोति। राजा स एव भवति। सर्वे पुरुषाः राजा न भवितुमर्हन्ति। सर्वे पुरुषाः भवितुमर्हन्ति। तस्य राज्ञः आश्रिताः भवितुमर्हन्ति। कश्चन सेनापतिः भवितुमर्हति, कश्चन मन्त्री भवितुमर्हति, कश्चन वित्ताधिकारी भवितुमर्हति। सर्वे तस्यैव सेवनं कर्तुं शक्नुवन्ति इति सत्यं, किन्तु राजपदं कश्चन विशेष एव जनः प्राप्तुं शक्नोति। अतः समानाकारत्वादेव सर्वेषां राजत्वं न सिद्ध्यति। तथैव तस्मिन् विषये वदति अन्ये अल्पबुद्धयः तेषामेव अनुचराः भवन्ति। तेषां माने राजपद विभूषितानां ये विचक्षणाः पुरुषाः सन्ति, तेषाम् अन्ये पुरुषाः ये सामान्याः पुरुषाः सन्ति अल्पबुद्धयः, तदपेक्षया अल्पबुद्धयः सन्ति, ते किं कुर्वन्ति? ते तम् अनुचरन्ति, तस्य सेवां कुर्वन्ति, तस्य नानाप्रकारेण उपकारं कुर्वन्ति इति सत्यं। राजपदं सः अलङ्करोति। राजपद अलङ्करणेपि एतेषां सामान्यपुरुषाणां तत्रापि योगदानं वर्तते। एवमेव अन्ये ये भावाः सन्ति व्यभिचारी प्रवृत्तयः, ते भावाः सन्ति इति सत्यं, किन्तु स्थायी भावाः ये सन्ति ते कीदृशाः भवन्ति? प्रधानाः भवन्ति। अर्थात् ते अस्माकं हृदये वासनात्मतया स्थिताः भवन्ति। नाना भावनाभिः ते सम्बद्धाः भवन्ति। जन्म जन्मान्तरानुभूत संस्काराः ये अस्माकं सन्ति, तेषाम् अनुभूतीनां तत्रैव सन्निवेशः वर्तते। ते अथवा अनुभूतिरूपाः एव ते भावाः भवन्ति, स्थायी भावाः। अतः त एव रसत्वं प्राप्नुवन्ति। अन्ये भावाः व्यभिचारिणः भवन्तु, सात्विकाः भवन्तु, अन्ये ये केचन भावाः सन्ति, ते सर्वे भावाः तान् उपाश्रिताः भवन्ति। तेषाम् एव स्थायी भावानाम् अनुचररूपेण कार्यं कुर्वन्ति।
सेवनं कुर्वन्ति। यथा राजा गुप्तचरादि माध्यमेन राज्यस्य समाचारान् समवाप्य पुनः निर्णयद्वारेण प्रजाः रञ्जयति, तद्वत् तो अत्र योगदानं कस्य वर्तते? गुप्तचरस्य वर्तते। गुप्तचरोऽपि पुरुषः, राजापि पुरुषः, किन्तु राजत्वं तत्रैव शोभते, गुप्तचरस्य तु गुप्तचर कर्म एव शोभते। तद्वत् एते व्यभिचारिप्रवृत्तयः एतान् स्थायी भावान् अनुचरन्ति, एतेषां सर्वथा साहाय्यं कुर्वन्ति। अत एव प्राधान्यं वर्तते स्थायी भावानां, त एव रसत्वं गच्छन्ति, अन्ये तु रसत्वं न गच्छन्ति। तदनन्तरं बहवाश्रयत्वात् स्वामीभूताः स्थायिनो भावाः। अन्येषां व्यभिचारी भावानाम् अथ च सात्विकादि भावानां सर्वेषाम् एते आश्रयभूता। यथा राजा अस्माकम् आश्रयः, तथैव स्थायी भाव प्रवृत्तीनाम् आश्रयभूतः कः वर्तते? तथैव व्यभिचारी प्रवृत्ति भावानाम् आश्रयभूतः कः वर्तते? स्थायी भावः वर्तते। स्थायी भावः तो बहवाश्रयः वर्तते, बहूनां भावानाम् आश्रयः वर्तते, तस्मात् स्वामीभूताः के सन्ति? स्थायी भावाः स्वामीभूताः सन्ति। तद्वत् स्थानीय पुरुष गुणभूता अन्ये भावाः तान् गुणतया श्रयन्ते। तथैव स्थानीय पुरुष गुण विशेषा यथा अन्ये पुरुषाः राजानम् अनुचरन्ति, तद्वत् अन्ये भावाः कीदृशाः सन्ति? स्थानीय पुरुष गुणभूता। यथा अन्ये राजेतर पुरुषाः ये सन्ति ते राजाश्रिताः भवन्ति गुणतया गौणरूपेण, तथैव अन्ये भावाः गुणतया स्थायिनमेव आश्रयन्ते, स्थायी भावानामेव आश्रयं स्वीकुर्वन्ति। स्थायी भावाः रसत्वम् आप्नुवन्ति, तन्माध्यमेनैव स्थायी भावाः ये सन्ति ते रसत्वम् आप्नुवन्ति, रसरूपेण परिणमन्ते। त एव रसपदवाच्या भवन्ति। यथा रतिः शृङ्गारपदवाच्या भवति, हासः हासरसस्य यः स्थायी भावः वर्तते सोऽपि रसत्वं प्राप्नोति। करुणरसस्य यः स्थायी भावः वर्तते शोकः, सोऽपि करुणरूपेण एवं करुणरूपेण परिणतिं प्राप्नोति। अत्राह को दृष्टान्त इति अत्र पुनः प्रश्नं करोति। अत्र कः दृष्टान्तः वर्तते? कस्यचित् आचार्यस्य अथवा कस्यचित् पुरुषस्य अथवा कस्यचित् मुनेः वचनमात्रेण कश्चन सिद्धान्तः न भवितुमर्हति। तत्र दृष्टान्तोऽपि अपेक्षितः भवति। कथं, केन प्रकारेण? तो अत्र को दृष्टान्त इति अस्मिन् विषये दृष्टान्तः कः वर्तते? भवान् तु प्रतिपादयति स्वसिद्धान्तानुसारम्, अथवा भवतां या मनोदशा वर्तते तदनुसारं भवान् प्रतिपादयन् अस्ति। तो भवताम् एतत् सर्वं वयं कथं स्वीकर्तुं शक्नुमः? सः वदति यथा नरेन्द्रो बहुजन परिवारोऽपि स एव नाम लभते नान्यः सुमहानपि पुरुषः, तथा विभावानुभाव व्यभिचारी परिवृतः स्थायी भावो रसनाम लभते। अत्र वदति यथा नरेन्द्रः बहुजन परिवारः अस्ति, बहूनां जनानां परिवारः नरेन्द्रस्य समग्रा प्रजाया वर्तते। सा समग्रा प्रजा राज्ञः परिवारभूता भवति। अथवा एतदपि वक्तुं शक्यते यत् राज्ञः राजसत्तायाम् अमात्यादयः, सेनापतयः, सैनिकाः, वित्ताधिकारिणः, अन्ये च ये गुप्तचराः ये केचन सन्ति ते सर्वे राजपरिवारे एव सन्ति। तो बहुजन परिवारोऽपि राजा, बहूनां जनानां परिवारः राज्ञः अस्ति, राजपरिवारे एव ते निवसन्ति। राजपदवाच्याः अपि भवन्ति राजपुरुषः इति। तो अत्र राज्ञः पुरुषः, राजसम्बन्धी पुरुषः इत्येवं रूपेण तस्य बोधः भवति। तो बहुजन परिवारः अस्ति, किन्तु स एव नाम लभते नान्यः सुमहानपि पुरुषः। अन्ये महान्तः अमात्यादयः कदाचित् नृपापेक्षया अधिकं जानन्ति,
तेषां विद्या अपि प्रबला भवति, तेषां सर्वम् अस्ति, किन्तु तच्चातुर्यं यच्चातुर्यं राजनि वर्तते तच्चातुर्यम् अमात्येपि न भवति, सेनानायकेपि न भवति, वित्त मंत्री अथवा वित्ताधिकारी या भवति तस्मिन्नपि न भवति, सैनिकेषु अपि नास्ति। तो राजपदवाच्यः कः भवति? बहुजनपरिवारोऽपि राजपदवाच्यः कश्चन पुरुषविशेषः भवति, स एव राजा भवति। तथैव विभावानुभाव व्यभिचारी परिवृतः विभावेन अनुभावेन व्यभिचारिणा सात्विक भावेन सर्वैः बहुभिः भावैः परिवृतः यः स्थायी भावः वर्तते स एव रसनाम लभते। रसपदवाच्यः स एव भवति, अन्ये सर्वे रसपदवाच्याः न भवन्ति इति उत्तरं भरतमुनिः अत्र ददाति। स्थायिनां प्राधान्ये स्थायी भावः राजा वर्तते, अन्ये सर्वे भावाः तस्य परिवार सदस्याः भवन्ति। परिवार सदस्यान् विनापि राजा कार्यं न कर्तुं शक्नोति, किन्तु ते सर्वे परिवार सदस्याः राजा अपि न भवितुम् अर्हन्ति। एतत् अयं प्रतिपादितवान्। अत्र एकः श्लोकः बहु सम्यक्तया दत्तः वर्तते भरतमुनिना। भवति चात्र श्लोकः यथा नराणां नृपतिः शिष्याणां च यथा गुरुः एवं हि सर्वभावानां भावः स्थायी महानिह। वदन्ति यथा नराणां नृपतिः, नरेषु, तो नरेषु पुरुषो नराः सर्वे पुरुषाः सन्ति और राजा अपि पुरुषः, किन्तु प्राधान्यं कस्य वर्तते? राजत्वं कः प्राप्नोति? नृपतिरेव राजत्वं प्राप्नोति। शिष्याः अपि सर्वे पुरुषाः सन्ति, गुरुः अपि पुरुषः वर्तते, किन्तु स्वविद्यावैभवात्, स्वाध्यापनपटुत्वात्, स्वकौशलात् शिष्येषु गुरुः प्राधान्यं। गुरुरेव गुरुपदवाच्या भवति, शिष्याः गुरुपदवाच्या न भवन्ति। एवं ही अर्थात एवं प्रकारेणैव सर्वभावानां यावन्तः 49 भावाः सन्ति, तेषु भावेषु स्थायी इह स्थायी भावः महान्। स्थायी भावः महान् अर्थात स्थायी भावः सर्वप्रधानः वर्तते। स एव मुख्यतया तत्र स एव प्रामुख्यं भजते, तस्यैव रसत्वं भवति, अन्येषां भावानां रसत्वं न भवति। उसे वदन्ति लक्षणं खलु पूर्वम् अभिहितं येषां रससंज्ञकानां। ये रससंज्ञकाः स्थायी भावाः सन्ति, तत्तत् रसरूपेण येषां परिणतिः भवति स्थायी भावानां, तेषां मया किं कृतमस्ति? रससंज्ञकानां लक्षणं पूर्वम् अभिहितं। रससंज्ञकानां स्थायी भावानां लक्षणं पूर्वं 6ठे अध्याये मया उक्तमेव। इदानीं भाव सामान्य लक्षणम् अभिधास्यामः। इदानीं भाव सामान्यानां लक्षणमेव अहं वदिष्यामि। कथं तेषाम् अस्माभिः परिचयः प्राप्तव्यः, किं तेषां लक्षणं भवति, कथं तस्य अभिनयः करणीयः, तत्र के भावाः कस्मिन् प्रसंगे अस्माभिः अभिनेयः इति सर्वं सामान्यतया अत्र वदिष्यति। स वदति आदौ स्थायी भावान् वक्ष्यामः। सर्वप्रधानत्वात् एकवारम् अहम् अत्रैव स्थायी भावानां संक्षेपेण व्याख्यानं करोमि। तो आदौ सर्वप्रधानः रसः वर्तते शृङ्गारः। यतोहि शृङ्गारः सर्वजनसंवेद्यः वर्तते। अहं तु वदामि सर्वप्राणिसंवेद्यः वर्तते। तो शृङ्गारस्य स्थायी भावः वर्तते रतिः। रतिः शृङ्गारस्य स्थायी भावः। तो सा कीदृशी अस्ति रतिः, अथ च कैः विभावैः सा रतिः समुत्पद्यते, कैश्च अनुभावैः सा तस्याः अभिनयः करणीयः इति वक्तुं प्रयतते भरतमुनिः। रतिर्नाम प्रमोदात्मिका। रतिः कीदृशी भवति?
रति प्रमोदात्मिका भवति, आमोदात्मिका भवति, आनंदप्रदायिनी भवति। अथ च ऋतुमाल्यानुलेपनाभरण भोजन वर भवनानुभवन अप्रतिकूल्यादिभिर्विभावैः समुत्पद्यते। ऋतु माल्यानुलेपन आभरण भोजन वर भवनानुभवन अप्रातिकूल्यादिभिः विभावैः सा रतिः समुत्पद्यते। कथम समुत्पद्यते? ऋतु माल्यम यद् भवति अनुलेपनेन आभरणेन प्रियजनेन उत्तम भोजनेन सुंदर भवनस्य अनुभवनेन अर्थात सुंदर भवनस्य उपभोगेन अप्रतिकूलतया अर्थात अनुकूलतया एते ये विभावाः सन्ति तैः विभावैः सा प्रमोदात्मिका रतिः उत्पद्यते। एक बार पुनः श्रोतव्यम। रतिः आमोदात्मिका वर्तते, आनंदप्रदायिनी वर्तते। सा ऋतुमाल्यादिना अनुलेपनेन आभरणेन भोजनेन वरभवनानुभवनं वरं श्रेष्ठं यद् भवनं वर्तते अर्थात सुंदरम यद् भवनं वर्तते तस्य अनुभवनेन अर्थात अनुभवेन उपभोगेन अप्रतिकूलतया अर्थात अनुकूलतया एते ये विभावाः सन्ति तैः सा रतिः उत्पद्यते। ताम अभिनयेत् स्मित वदन मधुर कथन भ्रूक्षेप कटाक्षादिभिः अनुभावैः। तस्याः रतेः कथम अभिनयः करणीयः? ते वदन्ति स्मितेन वदन स्मित वदनेन यत्र मंदहासः स्यात् अतीव विनम्र मुखम यद्भवति तेन अथ च मधुर कथनेन मधुरया वाण्या भ्रूक्षेपेण कटाक्षादिभिः अनुभावैः तस्याः रतेः अभिनयः करणीयः। अन्यैः कठोरादि मुखाकृत्या अथवा कठोरवचनैः अथवा अन्यैः अनुभावैः तस्याः रतेः अभिनयः भवितुं न अर्हति। अतः एतादृशैः अनुभावैः तस्याः अभिनयः करणीयः। अत्र श्लोकः अत्र माने अस्मिन् विषये रति विषये एकः श्लोकः प्रदत्तः वर्तते भरतमुनिना। इष्टार्थ विषय प्राप्त्या रतिरुत्युपजायते। इष्टार्थ अर्थात अभीष्ट वस्तुनः प्राप्त्या, इष्टार्थ विषय प्राप्त्या अर्थात भवताम् अभीष्ट वस्तु यदा अभीष्ट वस्तुनः यदा प्राप्तिः भवति तदा तया प्राप्त्या एव रतिः उपजायते, रतिः उत्पद्यते, अन्यथा तो रतिः न उत्पद्यते। सौम्यत्वात् अभिनेया सा वांग माधुर्यांग चेष्टितैः। सा वांग माधुर्यात् माने वाण्याः माधुर्येण मधुरवचनेन अथ च अंगचेष्टितैः आंगिकचेष्टाभिः तस्याः असौम्य भावेन न तो क्रुद्ध भावेन। क्रुद्ध भावः यदि तत्र आयाति तर्हि रतिः भवितुं न अर्हति, अन्यः कश्चन भावः तत्र आगमिष्यति। अतीव सावधानेन रतेः अभिनयः करणीयः। तते वदन्ति इष्टार्थविषय प्राप्त्या रतिरित्युपजायते सौम्यत्वादभिनेया सा वाङ्माधुर्याङ्गचेष्टितैः वाङ्माधुर्यादिचेष्टितैः वाङ्माधुर्यादिचेष्टाभिः तस्याः सौम्यत्वात् अतीव सौम्य रूपेण तत्र क्रूरता मुखमण्डले न स्यात् अथवा क्रूरता कदाचिदपि व्यवहारे न स्यात्। नायकः नायिकां प्रति अथवा नायिका नायकं प्रति यत्किमपि व्यवहारं करोति तत्र सर्वत्र किं भवेत्?
सौम्यता अवश्यमेव भवेत्। सौम्यतां विना तस्य अभिनयः भवितुं नार्हति। इदानीं द्वितीयः स्थायी भावः वर्तते हासः। हास्यरसस्य स्थायी भावः हासः अस्ति। हास एव हास्यरसत्वेन परिणमति। तो इदानीं वदति हासो नाम परचेष्टानुकरण कुहुका संबद्ध प्रलाप पौरोभाग्य मौर्ख्यादिभिर्विभावैः समुत्पद्यते। यह हासः स्थायी भावः वर्तते। स्थायी भावः यद्यपि वर्तते कुत्र विद्यमानः अस्ति, अस्माकं हृदये विद्यमानः वर्तते। रसानुभूतिप्रकरणे तत्सर्वं भवद्भिः पठितं स्यात्, अथ च अग्रेपि रसगङ्गाधरप्रभृतिग्रन्थेषु पठिष्यते कथं रसानुभूतिः भवति। तो अत्र हासः स्थायी भावः कथम् उत्पद्यते ते वदन्ति परचेष्टानुकरण अर्थात ये अन्य जनाः सन्ति, पर पुरुषाः सन्ति, तेषां चेष्टायाः अनुकरणेन, स्वस्य चेष्टायाः अनुकरणेन हासः न उत्पद्यते, परेषां चेष्टानाम् अनुकरणेन हासः उत्पद्यते। अथ च किं भवति कुहकेन पार्श्वभागस्य अथवा अस्य कंठप्रदेशस्य संस्पर्शेन हासः कथंचित् उत्पद्यते। एवमेव असंबद्ध प्रलापेन, असंबद्ध प्रलापः यः भवति, यथा अभिज्ञानशाकुन्तलादौ पश्यन्तु माढव्यः किं किं वदति, किं मोदकखादिकायाम् अथवा स्वप्नवासो दत्ते वसन्तकः एकः अस्ति विदूषकः, सः कथं कथं करोति, किं किं वदति, तस्य सर्वस्य स्मरणं करोतु, तो सः असंबद्ध प्रलापी भवति। तो असंबद्ध प्रलापेन पौरोभाग्य मौर्खादिभिः विभावैः, माने कुटिलता पूर्णा या चेष्टा अस्ति तया अथवा कुटिलता पूर्णानि यानि कार्याणि सन्ति तैः कार्यैः तथा च मौर्ख्यादिभिः माने मूर्खता संबंधीनि यानि कार्याणि सन्ति तादृशैः विभावैः हासः समुत्पद्यते, हासस्य उत्पत्तिः भवति। तमभिनयेत् पूर्वोक्तैः हसितादिभिः अनुभावैः। पूर्वोक्तैः पूर्वं षष्ठे अध्याये हास्यरसप्रसंगे हासस्यापि भेदाः कि उत्तम पुरुषस्य हासः कीदृशः भवति, मध्यम पुरुषस्य हासः कीदृशः भवति, अधमस्य हासः कीदृशः भवति, अतिहसितम् उपहसितं स्मितम् इत्यादि रूपेण तत्र यत् उक्तं वर्तते तादृशहस्तादिभिः अनुभावैः हासस्य अभिनयः करणीयः। यदि तादृश हासाः नाङ्गीक्रियन्ते अभिनेत्रा तर्हि हासस्य सम्यक्तया अभिनयः भवितुं नार्हति। अत्र पुनः वदन्ति भवति चात्र श्लोके किं कुर्वन्ति एते आचार्याः, पूर्वं व्याख्यातं यत् समग्रं तत्त्वमस्ति तत् समग्रं तत्त्वम् एकस्मिन् पद्ये उपस्थापयन्ति। तेन अस्माकं कंठस्थीकरणे अथ च तस्य परिज्ञाने अस्माकं महत् सारल्यम् आयाति। क्वचित् पूर्वाचार्य प्रणीताः अथवा लोके प्रसिद्धाः अथवा परंपरायां प्रसिद्धाः अपि श्लोकाः एतैः आचार्यैः अत्र प्रस्तूयन्ते, सा अपि भिन्ना कथा। तो अत्र एकः श्लोकः अस्ति, ते पूर्वम् उपरि यत् प्रतिपादितवन्तः तदेव अस्मिन् श्लोके वदन्ति। परचेष्टानुकरणात् हासः समुपजायते। परचेष्टानुकरणात्, परस्य चेष्टायाः अनुकरणेन हासः समुपजायते, हासस्य उत्पत्तिः भवति। स्मितहासातिहसितैः अभिनेयः स पंडितैः। पंडितैः बुधैः विद्वद्भिः किं करणीयं, स्मितेन हसितेन अथवा अति हसितेन अस्य हासस्य अभिनयः
बुधैः करणीयः। पंडितैः इति पदस्य प्रयोगम् एते कुर्वन्ति। किमर्थम् एतादृशं प्रयोगं कुर्वन्तः सन्ति? यतोहि तत्र अस्माभिः यः पण्डितः स्यात् स एव ज्ञातुं शक्नोति यत् कुत्र स्मितस्य प्रयोगः करणीयः, कुत्र हसितस्य प्रयोगः करणीयः, कुत्र च अतिहसितस्य प्रयोगः करणीयः। यादृशं पात्रं वर्तते यस्य अभिनयः सः करोति तादृश हासस्य प्रयोगः तत्र करणीयः। एवं शोकस्य इदानीं हासस्य व्याख्यानं कृत्वा शोकस्य विषये वदन्ति। शोको नाम इष्टजन वियोग विभवनाश वध बंधु दुःखानुभवनादिभिर्विभावैः समुत्पद्यते। वदन्ति शोकः कथमुत्पद्यते? इष्टजन वियोगात्। इष्टजन वियोगाख्या यः विभावः वर्तते तत्र इष्टजन वियोगः विभावत्वेन परिगण्यते। तो इष्टजन अस्माकं यः अतीव प्रियजनः वर्तते, यथा अभिमन्युः दिवंगतः। अभिमन्योः दिवागमनानन्तरम् अर्जुनस्य कीदृशी अवस्था जाता, अथवा द्रोणाचार्यस्य मृत्योः अनन्तरम् अश्वत्थाम्नः कीदृशी अवस्था जाता। भवतां पाठ्यक्रमे इदानीं वेणीसंहारनाटकम् अस्ति वा न वा, किन्तु पूर्वं पठितं स्यात्। बहुत्र इष्टजननाशः यत्र यत्र भवति तदैव शोकः, करुणरसस्य प्रसक्तिः तदैव भवति, तत्रैव भवति। तो इष्टजन वियोगात् विभवनाशेन, विभवनाश धनादिनाशः यदा भवति, अग्निदाहः जायते। भवता पठितं स्यात् स्वप्नवासवदत्तं नाम नाटके। तत्र वासवदत्ता यद्यपि मृता न आसीत्, न वा दग्धा आसीत्, किन्तु राज्ञः परिज्ञाने तस्याः सा दग्धा इत्येव आसीत्। सा वासवदत्ता अग्निदाहे दग्धा, तस्याः रक्षायां यौगन्धरायणोऽपि तत्रैव पतित्वा नष्टः इति जनाः प्रचारयन्ति। तच्छ्रुत्वा उदयनः अतीव दुःखम् अनुभवति। तो तत्र वासवदत्तायाः यः वियोगः वर्तते स इष्टजन वियोगः वर्तते। लावाण के ग्रामे हुतवहेन अग्निना यत्किमपि सर्वं दग्धम् अस्ति सः विभवनाशः वर्तते। वधेन बन्धेन यदा बन्धनं कुर्वन्ति शत्रोः कस्यचित् बन्धनम् अपि क्रियते। दुःखानुभवनादिभिः, दुःखस्य अनुभवनं, दुःखस्य अनुभूतिः, तैः एतादृशैः विभावैः शोको नाम यः स्थायी भावः अस्ति सः उत्पद्यते। शोकस्य उत्पत्तिः तदैव भवति, अन्यथा शोकः भवितुं नार्हति। विप्रलम्भशृङ्गारे शोकः स्थायी भावः न भवितुं, मेघदूते शोकः स्थायी भावः नास्ति, रतिरेव स्थायी भावः। विप्रलम्भशृङ्गारः रसः भवितुमर्हति, तो समुत्पद्यते। तस्य अस्त्रपात परिदेवित विलपित वैवर्ण्य स्वरभेद स्रस्तगात्रता भूमिपतन सस्वन रुदित आक्रंदित दीर्घ निःश्वसित जडता उन्माद मोह मरणादिभिः अनुभावैः अभिनयः प्रयोक्तव्यः। तस्य अर्थात् शोकस्य कथम अभिनयः प्रयोक्तव्यः, कैः अनुभावैः तस्य अभिनयः प्रयोक्तव्यः। तो सः वदति अस्त्रपातेन अनुभावेन। अस्त्रपात माने अश्रुपातेन। वासवदत्तायाः यदा मरणं भवति तदा उदयनस्य कीदृशी अवस्था अस्ति भवान् ब्रह्मचारिणः मुखात् श्रुत्वा ज्ञातुं शक्नोति। ब्रह्मचारी वदति किं कथं राजा विलपन् अस्ति इति इहतया सह हसितम्, इहतया सह कथितम् इति तया सह उपविष्टं बहु किमपि वदन् राजा सर्वत्र जल्पति। और ब्रह्मचारी वदति धन्या शास्त्रीयां तथा वेत्ति भर्ता भर्तुः स्नेहात् सा हि दग्धाप्यदग्धा। यद्यपि वासवदत्ता दग्धा अस्ति किन्तु भर्तुः स्नेहात्
इदानीमपि दग्धापि सा अदग्धा वर्तते। राज्ञः स्नेहे राज्ञः हृदये तस्याः तादृशं स्थानं वर्तते यद् दिवंगतापि सा दिवंगता नास्ति, तस्य हृदये विद्यमाना वर्तते। तो अस्त्रपात परिदेवितमपि तत्रैव आयाति, विलापः पुनः परिदेवितं विलपितं वैवर्णं माने मुखमंडले यद् वैवर्ण्यम् अस्ति, विवर्णता तेन, अथ च स्वरभेदः अर्थात् स्वरभङ्गः। यथा भवान्, यद्यपि तत्र शोकः नास्ति, किन्तु तत्र कालिदासः अभिज्ञानशाकुन्तले यास्यत्यद्य शकुन्तलेति हृदयं संस्पृष्टमुत्कण्ठया कण्ठस्तम्भितवाश्ववृत्तिः, कण्ठस्तम्भः या भवति। तत्र वियोगस्य यद्यपि केवलं कल्पनामात्रेण तस्य मुनेः तादृशी अवस्था भवति, अत्र मरणानन्तरं तादृशकण्ठस्तम्भः। तो स्वरभङ्गः, पुनः स्रस्तगात्रता अर्थात् शरीरशैथिल्येन, स्रस्तगात्रता शरीरशैथिल्येन, भूमिपतनं, भूमौ सः शोककारणात् बहु पतति, इतस्ततः भूमौ पतति, रोदिति, वक्षस्थलं ताडयति, एवं बहु किमपि भवति। तत्सर्वं भूमौ पतनं, पुनः किं सस्वनरुदितं अर्थात् अतीव स्वरे तीव्रस्वरेण यत् रोदनं भवति तत् आक्रन्दितं क्रन्दनं पुनः दीर्घनिश्वासं स्वीकृत्य, अथ च जडतया उन्मादेन मोहेन मरणादिभिः अनुभावयितुं, मरणशब्दस्य मरणवत्, मरणं यदि भविष्यति तर्हि अभिनयः एव न भवितुमर्हति। अतः मरणवत् यत् कष्टमस्ति तादृशेन अभिनयेन तस्य तादृशेन अनुभावेन तस्य शोकस्य अभिनयः प्रयोक्तव्यः। एतादृशं शोकस्य अभिनयः अतीव कठिनः वर्तते। तो एतत् सर्वम् एते ये अनुभावाः सन्ति तस्य परिज्ञानं यावत् न भवति तावत् एतेषाम् अभिनयः भवितुं न अर्हति। अतः अस्य अभिनयः एतादृशविभावादिभिः प्रयोक्तव्यः इति भरतमुनिः अत्र निर्धारयति। पुनः रोदनम् इति ते उक्तवन्तः सन्ति। तो रोदनं कतिविधं भवति, कथं रोदनं भवितुमर्हति। आनन्देपि रोदनं भवति, यदा अस्माकं महती काचित् परिलब्धिः भवति, अस्माकं जीवने महान् आनन्दानुभूतिः यदा जायते तदापि अश्रुप्रवाहः भवति। पुनः काचित् पीडा यदा भवति अस्माकं शरीरे तदापि रोदनं भवति। पुनः केनचित् सह अथवा कस्मिंश्चित् या अथवा कस्यामपि यदस्माकम् ईर्ष्याया भवति ईर्ष्यया अपि रोदनं भवति। यतः भरतमुनिः वदति रुदितम् अत्र त्रिविधं, रुदितं रोदनम् अत्र त्रिविधं वर्तते, त्रिप्रकारकम्। आनन्दजम् एकम्, अपरम् आर्तिजम् अर्थात् पीडाजन्यम्, और ईर्ष्या समुद्भवं चेति ईर्ष्यया इति त्रिविधं रोदनं भवति। ते वदन्ति एतत् त्रिविधं यद् रोदनम् अस्ति तस्यापि अस्माकं परिज्ञानं स्यात्। तत्र शोकसमये आनन्दजं यत् रोदनम् अस्ति तन्न करणीयम्। भवन्ति चात्र आर्याणां माध्यमेन ते अस्य व्याख्यानं कुर्वन्ति अथवा उपसंहरन्ति। आनन्देर्ष्यार्तिकृतं त्रिविधं रुदितं सदा बुधैः गेयं, बुधैः सदा रुदितं त्रिविधं गेयं। त्रिप्रकारकं रोदनं भवति। एतद् बुधैः विद्वद्भिः अवश्यं गेयं, तस्य ज्ञानम् अवश्यं भवेत्। कथम्? आनन्देर्ष्यार्तिकृतम्, आनन्दकृतम् आनन्दाश्रुप्रवाहः, ईर्ष्याकृतम् ईर्ष्याश्रुप्रवाहः, अथ च अर्तिकृतं पीडयाश्रुप्रवाहः। अर्तिः पीडा। तस्य त्वभिनययोगान् विभावगतितः प्रवक्ष्यामि। तो विभावगतितः
तस्य अभिनय योगम अहम प्रवक्ष्यामि कथयिष्यामि। हर्षोत्फुल्ल कपोलम सानुस्मरणात् अपांग विस्तृताश्रम रोमांच गात्रम अनिभृतम आनंद समुद्भवम भवति। आनंद समुद्भवम आनंदजम यत् रोदनम भवति तत्कीदृशम भवति। हर्षोत्फुल्ल कपोलम हर्षेण तस्य कपोलौ उत्फुल्लितौ भवतः सा अतीव प्रसन्नमुखं भवति। प्रसन्नमुखमण्डलेन तस्य आनन्दजन्यरोदनस्य अभिनयः करणीयः। अथ च सानुस्मरणात् अपांग विस्तृताश्रम। सानुस्मरणात् अर्थात स्मरेण सहितम अपांगेन, अपांग नेत्रस्य यः कोणः वर्तते सा अपांग पदवाच्यः भवति। स्मरणेन सह अपांगेन तत्र अश्रुप्रवाहः स्यात्। अथ च तत्र किं भवति? सानुस्मरणात् अपांग विस्तृताश्रम रोमांच गात्रमनिभृतम आनंद समुद्भवम भवति। तत्र रोमांचम भवति। कुत्र रोमांचनम भवति? शरीरे। तो रोमांच गात्रम अनिभृतम माने अश्रुप्रवाह सातत्येन भवति। तो एतादृशः भावः यत्र आयाति सः आनंद समुद्भवं रोदनं भवति। तस्य उत्पत्ति आनंदेन जाता वर्तते इति भवद्भिः ज्ञेयम् इति भवद्भिः ज्ञातव्यम्। पर्याप्त विमुक्ताश्रम सस्वनम अस्वस्थ गात्र गति चेष्टम भूमि निपात निवर्तित विलपित वित्यार्तिजम भवति। इदानीम् अर्तिजम यदस्ति रोदनं तस्य अर्तिजस्य रोदनस्य कीदृशं स्वरूपं भवति तद्रोदनं कथं करणीयम् इति वदन्ति। पर्याप्त विमुक्ताश्रम पर्याप्त रूपेण तत्र अश्रु प्रवाह भवति। अश्रु तो पर्याप्त रूपेण तत्र अश्रूणां विमुक्तिः भवति अर्थात अश्रूणां प्रवाहः भवति। सस्वनम अर्थात तत्र उच्चस्वरेण रोदनं भवति। यः यद् अर्तिजं रोदनम् अस्ति तत्र सस्वरम् अतीव उच्चस्वरेण रोदनं कुर्वन्ति। पुनः अस्वस्थ गात्र गति चेष्टितं गात्रं यदस्ति शरीरं शरीरस्य अचेष्टानां या दशा भवति सा अस्वस्था भवति। तत्र शैथिल्यम् आयाति और तत्र भूमि निपातः भूमौ निपतति। निवर्तित विलपितं भूमि निपात निवर्तितं भूमौ भूयो भूयः सः पतति और विलपति। एतादृशं यद् रोदनमस्ति तद्रोदनम् अर्तिजं भवति। अर्तिजम् इदं रोदनम् इति अवगन्तव्यम्। पुनः प्रस्फुरितौष्ठकपोलं सशिरः कंपं प्रस्फुरितौष्ठकपोलं सशिरः कंपं तथा सन्निश्वासं भ्रकुटीकटाक्षकुटिलं स्त्रीणाम् ईर्ष्याकृतं भवति। ईर्ष्याकृतं रोदनं यदस्ति तस्य ईर्ष्याकृतस्य रोदनस्य लक्षणं वदन्ति। तत्र विशिष्य स्त्रीणामेव भवति। यथा ईर्ष्या कुत्र भवति? समान प्रीतिस्थले यथा काचित् यदा तस्याः सपत्नी आयाति पत्युः अनुरागः तत्र वर्तते तत्र आधिक्येन वर्तते तदा ईर्ष्या रोदनं भवति। नाटिकासु एतादृश्याः कथाः बहुविधाः वर्णिताः सन्ति। यथा रत्नावल्यामपि पश्यन्तु अथवा बह्व्यः नाटिकाः सन्ति। अथ च षट्टकेषु अपि तादृशी स्थितिः
वर्णिता अस्ति। तो ईर्ष्या रोदनं भवति। तो ते वदन्ति स्त्रीणाम् एव ईर्ष्या कृतं प्रायशः भवति, न तु पुरुषाणां। तो तत्र प्रस्फुरितौष्ठकपोलं तत्र कपोले अथ च अधरयोः प्रस्फुरत्ता आयाति, कंपनं भवति। ईर्ष्या यत् रोदनं भवति तत्र कपोलयोः अथ च अधरे प्रस्फुरत्ता आयाति, अर्थात कंपनं भवति। सशिरः कंपं, शिरः कंपनं भवति। सनिःश्वासं, निःश्वासः दीर्घश्वासः आयाति। भ्रकुटी कटाक्ष कुटिलं, भ्रकुटी कटाक्ष कुटिलं, भ्रकुटी या भवति तत्र कौटिल्यम् आयाति, कटाक्षेपि कौटिल्यम् आयाति। एतादृशम् ईर्ष्याकृतं रोदनं भवति। एतत्तु प्रायशः स्त्रीणामेव भवति। कारणमपेक्षमाणः प्रायेण आयासलिङ्गसंयुक्तः, कारणमपेक्षमाणः प्रायेण आयासलिङ्गसंयुक्तः वीररसान्तरचारी कार्यः कृतको भवेच्छोकः। वदन्ति कारणमपेक्षमाणः प्रायेण आयासलिङ्गित आयासलिङ्गसंयुक्तः वीररसान्तरचारी कार्यः कृतको भवेच्छोकः। ते वदन्ति कि कारणमपेक्षमाणः, अत्र किं भवति, कस्यचित् कारणस्य अपेक्षा भवति। अस्मिन् रोदने किं भवति, कस्यचित् कारणस्य अपेक्षा भवति। आयास लिङ्गसंयुक्तः, प्रायशः आयासः अर्थात प्रयासः। तो प्रयासस्य यानि लक्षणानि भवन्ति तैः लक्षणैः युक्तः अथ च वीररसान्तरचारी वीररसस्य मध्ये संचरणं यः करोति सः शोकः कृतकः शोकः भवति। अयं न तु आनन्दजा भवति, न वा आर्तिजा भवति, न वा ईर्ष्यासमुद्भवः भवति। रोदनम्, अत्र रोदनं नास्ति, अत्र शोकः वर्तते। तो शोके किं भवति, शोकः वीररसान्तरचारी यः शोकः भवति सः कृतकः शोकः भवति इति भरतमुनिः प्रतिपादितवान् अस्ति। तो एवं भवता इदानीं स्थायी भावानां कथं प्राधान्यं भवति इति पठितम्। अथ च एतत् तत्र ज्ञातं यत् यथा पुरुषेषु कश्चन यः विलक्षणः पुरुषः भवति स एव राजा भवति, तथैव यद्यपि स्थायी भावः एव वर्तते तथापि तस्य प्राधान्यम् अस्त्येव। भवति श्लोकः अत्र, स्त्रीनीच प्रकृतिस्येव शोको व्यसनसम्भवः धैर्येणोत्तममध्यानां नीचानां रुदितेन च। इदानीं पुनः शोकः अभिमन्योः मरणेऽपि अभवत्, शोकः वासवदत्तायाः मरणेऽपि अभवत्। अन्यत्रापि बहुत्र प्रसङ्गाः सन्ति साहित्ये यत्र शोकस्य सन्निविष्टिः वर्तते, किन्तु एते वदन्ति स्त्रीनीच प्रकृतिष्वेष शोको व्यसन संभवः, व्यसनेन संभवः उत्पत्तिः यस्य तादृशः व्यसनसम्भूतः यः शोकः वर्तते सा स्त्रीषु अथ च नीच प्रकृतेः ये अभिनेतारः भवन्ति तेषु भवति। यः गभीरस्वभावः वर्तते तस्मिन् गभीरस्वभावे तादृशः शोकस्य प्रभावः न भवति। धैर्येणोत्तममध्यानाम्, उत्तमाः ये अभिनेतारः सन्ति, उत्तमपात्राणाम् अभिनयं ये कुर्वन्तः सन्ति, अथवा मध्यमस्तरीयाणां पात्राणां ये अभिनयं कुर्वाणाः सन्ति तेषां धैर्येण शोकः समुद्भवति। नीचानां रुदितेन, अधमाः ये सन्ति तेषामेव रोदनं भवति। तो रोदनस्य यद् व्याख्यानं मया कृतं वर्तते तत् स
सर्वत्र नान्वेति अपितु ये अधमाः सन्ति अथवा ये याः स्त्रियः सन्ति तासामेव शोके अथवा तेषामेव शोके रुदितस्य व्याप्तिः वर्तते। मध्यमानाम् उत्तमानां तु शोकः विलक्षणः एव भवति। तत्र धैर्येण शोकः आयाति, रोदनमस्ति, किन्तु तथा तादृशी विह्वलता तत्र न शोभते, तादृशः शोकः तत्र न शोभते। अतः एतदपि बुद्धैः पंडितैः विज्ञेयम्। एवं भवद्भिः शोकस्य व्याख्यानं श्रुतम्। अहं ग्रन्थस्य प्रतिपङ्क्तिपाठमपि कृतवान् अस्मि। अहं जानामि भवन्तः सर्वे छात्रावासं परित्यज्य अथवा अत्र जयपुरे सर्वं गृहे एव पुस्तकादिकं परित्यज्य सहसा यतोहि भवतां गमनम् अभवत्, अतः पुस्तकानि नीत्वा भवन्तः गतवन्तः वा न वा इति अहं न जानामि। सप्तमाध्यायस्य पुस्तकं भवतां सविधे अस्ति वा न वा, अस्य षष्ठाध्यायस्य पृथक्तया लभ्यते इति अहं दृष्टवान् अस्मि, किन्तु सप्तमाध्यायस्य पृथक् पुस्तकं क्वचित् लभ्यते वा न वा इति अहं न जानामि। अतः अहं प्रत्येकं पदं प्रत्येकां पङ्क्तिम् एकैकशः पठितवान् अस्मि। तेन अवश्यमेव भवतां कश्चन लाभः स्यात् इति मम विश्वासः वर्तते। अतः एतस्मिन् द्वितीये व्याख्याने केवलम् एतदेव उक्त्वा अहं विरमामि। पुनः क्रोधादीनाम् अवशिष्टभावानां स्थायिभावानां व्याख्यानं तृतीये व्याख्याने करिष्यते। धन्यवादः।